श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं षट्पञ्चाशः सर्गः कपिकलकलं श्रुत्वा विन्ध्यकन्दर निर्गतः सम्पातिः कपिकुलं विलोक्य चिरतराहारपरिकल्पनहर्षाद्विधिं प्रशंसन् कमेन सर्वभक्षणं प्रतिजज्ञे तदा कर्ण्य किन्नोगन्तो अंगदो रामकार्य सिद्धेः प्राक् प्राप्त प्राणसंशयेभ्यो अस्मत्तो रामोपकाराय रावण हस्तात् प्राप्त मृत्युजटायुः प्रशस्य अतर इत्युकीर्तयन् एतद्विपन् मूलभूतां कैकेयीं निनिन्द आकर्ण्येतन् निर्विन्नः सम्पादिरङ्गदं प्रति स्वस्य जटायुरग्रजत्वं विनिवेद्य तन्मरणावृत्तं पृच्छन् स्वस्य निर्दग्धपक्षत्वम् उक्त्वा आत्मानं पर्वतात् अवतारयितुं प्रार्थयते उपविष्टास्तु ते सर्वे यस्मिन् प्रायं गिरिस्थले हरयो रुद्रराजस्य तं देशमुपचक्रमे सम्पादिर्नाम नाम्ना तु चिरजीवी विहङ्गतः विहङ्गमः भ्राता जटायुष श्रीमान् विख्यातं बलपौरुषः विख्यातबलपौरुषः कन्दरादपि निष्क्रम्य सवि विन्ध्यस्य महागिरेः उपविष्टान् हरिं दृष्ट्वा हृष्टात्मा गिरमब्रवीत् विधिः किल नरं लोके विधानेनानुवर्तते यथायं विहितो भक्ष्याश् चिरान् मह्यमुपागतः परम्पराणां भक्षिष्ये वानराणां मृतं उपाचै तद्वच श्रुपक्षी तान् निरीक्ष्य प्लवङ्गमान् तस्य तद्वचनं श्रुत्वा भक्ष्यलुब्धस्य पक्षिणः अङ्गतः परमायस्तो अथाब्रवीत् पश्य सीतापदेशेन साक्षात् वैवस्वतो यमः इमं देशमनुप्राप्तो वानराणां विपत्तये रामस्य न कृतं कार्यं न कृतं राजशासनं हरिणामियमज्ञाता विपत्तिः सहसा गता वैदेह्या प्रियकामेन कृतं कर्म जटायुषा रुद्रराजेन यत्र यत्तत्र श्रुतं वस्तदशे शतः तथा सर्वाणि भूमानि निर्गत्यो निगतान्यपि प्रियं कुर्वन्ति रामस्य त्यक्त्वा प्राणान्यथा वयम् अन्योन्यमुपच कुर्वन्ति स्नेहकारुण्य यन्त्रिताः ततस्तस्योपकारार्थं त्यजतां मानमात्मना प्रियं कृतं हि रामस्य धर्मज्ञेन जटायुषा राघवार्थे परिश्रान्ता वयं सन्त्यक्तजीविताः कान्ताराणि प्रपन्ना स्म न च पश्याम मैथिलीं ससुखी रुद्रराजस्तु रावणेन हतोरणे मुक्तश्च सुग्रीवभयात् गतस्य परमां गतिं जटायुषो विनाशेन राज्ञो दशरथस्य च हरणेन च वैदेह्या संशयं हरयो गताः रामलक्ष्मणयोर्वासं मरण्येत् सह सीतया राघवस्य च बाणेन वालिनश्च तथावदं रामकोपात् अशेषाणां रक्षसां च तथावदं कैकेय्या वरदानेन इदं च विकृतं कृतम्
तदसुखमनुकीर्तितं वचो भुवि पतितांश निरीक्ष वानरान् वृषचकितमर्तिमहार मतिः कृपणमुदाहृतवान् स गृध्रराजः तत्तु श्रुत्वा तथा वाक्यमङ्गदस्य मुखोद्गतम् अब्रवीत् वचनम् तत्तु श्रुत्वा तथा वाक्यम् अङ्गदस्य मुखोद्गतम् अब्रवीद्वचनम् गृध्रस्तीक्ष्णतुण्डो महास्वनः कोऽयं गिरा घोषयति प्राणैः प्रियतरस्य मे जटायुषो वदं भ्रातुः कम्पयन्निव मे मनः कथमासीत् जनस्थाने युद्धं राक्षसगृध्रयोः नामधेयमिदं भ्रातुः चिरस्याद्य मया श्रुतम् इच्छेयं गिरिद दुर्गाश्च भवद्भिरवतारितुं यवीयसो गुणज्ञस्य श्लाघनीयस्य विक्रमैः अतिदीर्घस्य कालस्य परितुष्टोऽस्मि कीर्तवान् तदिच्छेयमहं श्रोतुं विनाशं वानरशभाः भ्रातुर्जटायुषस्तस्य जनस्थाननिवासिनः तस्यैव च मम भ्रातुः सखा दशरथः कथम् यस्य रामः प्रियः पुत्रो ज्येष्ठो गुरुजना प्रियः सं सूर्यो सूर्याशुदग्ध पक्षत्वान् न शक्नोमि विसर्पितुम् इच्छेयं पर्वतादस्मात् अवर्ततु मे मरिन्दमाः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे षट्पञ्चाशः सर्गः।